सवितुर्वरेण्यम् वरेण्यगुम् सवितुस्तत्तत्सवितुर्वरेण्यम् सवितुर्वरेण्यम् वरेण्यगुम् सवितुर्वरेण्यम् भर्गो भर्गो वरेण्यगुम् सवितुर्वरेण्यम् भर्गः वरेण्यम् भर्गो भर्गो वरेण्यम् भर्गो देवस्य भर्गो वरेण्यम् भर्गो देवस्य भर्गो देवस्य धीमहि देवस्य भर्गो देवस्य धीमहि देवस्य धीमहीति धीमहि धियो यो यो नो यो धियो यो नः यो नो यो नः प्रचोदयात् नो यो नः प्रचोदयात् नो नः प्रचोदयादिति प्रचोदयात् ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोमृतम् ब्रह्म भूर्भुवः सुवरो सहनावतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ गणानाम् त्वा गणपतिगुम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पतः नः शृण्वन्नोतिभिः सीदसादनम् ॐ महागणपतये नमः ॐ शं नो मित्रः शं वरुणः शं नो भवद्वर्यमा शं न इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्म वदिष्यामि ऋतम् वदिष्यामि सत्यम् वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ पूर्णमदः पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते